हृदय कमल मध्ये रागितं निर्विकल्पं सदा सदखिल भेदातीतमेक स्वरूपं प्रकृति विकृति शून्यं नित्यमानन्दमूर्तिं विमल परमहंसं रामकृष्णं भजामः विमल परमहंसं रामकृष्णं भजामः। इदानीं रामलालः भगवती काली संबद्ध गीतं गायन् अस्ति। भवदारिके भयहरे तव नाम श्रुतवानहम् अतः इदानीं त्वयि मम भारं स्थापितवानहम् अम्ब तारय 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 माम् अम्ब ब्रह्माण्डधारिणी त्वं ब्रह्माण्डव्यापिनी त्वं राधिका वा काली वा इति कः जानाति जीवे जीवे त्वमसि हे जननी मूलाधारकमले भवसि त्वं कुलकुण्डलिनी अम्ब तदूर्ध्वे स्वाधिष्ठाननामकमस्ति चतुर्दलपद्मे स्थितत्र तवाधिष्ठानं चतुर्दले भवसि त्वं कुलकुण्डलिनी षड्दलब्रह्मासने उपविश अम्ब त्वं तदूर्ध्वस्थे नाभिस्थाने मणिपुरे अम्ब नीलवर्णस्य दशदलपद्मं तत्र सुषुम्नापथद्वारा आगच्छसि जननी कमले कमले त्वं भवसि कमलकामिनी अम्ब तदूर्ध्वे हृदये अस्ति सुधा सरोवरः तत्र भवति द्वादशदलयुतमनोहररक्तपद्मं तत्र तव पादपद्मस्थापनात् भवति पद्मे प्रकाशः अम्ब हृदयस्थविभावरीतिमिरविनाशकप्रकाशः भवति अम्ब तदूर्ध्वे अस्ति कण्ठस्थले षोडशदलयुतधूम्रवर्णयुतपद्मं तत्पद्ममध्ये अस्ति सूक्ष्माकाशः सः आकाशः सकलः शुद्धः भवति अम्ब
तदूर्ध्वस्थललाटस्थानेऽस्ति द्विदलपद्मम् अत्र मनः सदा अभये आबद्धं भवति मम मनः जानाति अम्ब मम मनः उत्तमं न द्विदलपद्मे उपविश्य सदा जीवनरङ्गं पश्यति अम्ब तदूर्ध्वे मस्तकस्थाने अतिमनोहरं सहस्रदलपद्ममस्ति तस्य अन्तः तत्र तवास्ति परमशिवः शिवस्य समीपे उपविश अम्ब शिवे त्वमाद्या शक्तिः अम्ब जितेन्द्रियनारी योगी इन्द्राः मुनीन्द्राः त्वां ध्यायन्ति नगेन्द्रकुमारी हरशक्तिः त्वम् इदानीं नाशय मम भवपाशान् अम्ब त्वमाद्या शक्तिः त्वं पञ्चतत्त्वं को वा जानाति त्वां त्वं हि तत्त्वातीता हे अम्ब केवलं भक्तजनानां कृते त्वं साकारा पञ्चसु पञ्च यदा लीयन्ते तदा त्वं निराकारा